अथ 30 सर्गः। भित्त्वा तु ताम् गदाम् बाणैराघवो धर्मवत्सलः स्मयमान इदम् वाक्यम् संरब्धमिदमब्रवीत्। एतत्ते बलसर्वस्वम् दर्शितम् राक्षसाधमा शक्तिहीनतरो मत्तो वृथा त्वमुपगर्जसि। एषा बाणविनिर्भिन्ना गदा भूमितलम् गता अभिधानप्रगल्भस्य तव प्रत्ययघातिनी। यत्त्वयोक्तम् विनष्टानामिदमश्रुप्रमार्जनम् राक्षसानाम् करोमीति मिथ्या तदपि ते वचः। नीचस्य क्षुद्रशीलस्य मिथ्यावृत्तस्य रक्षसः प्राणानपहरिष्यामि गरुत्मानमृतम् यथा। अद्य ते भिन्नकण्ठस्य फेन बुद्बुदभूषितम् विदारितस्य मद्बाणैर्महीपास्यति शोणितम्। पांसुरूषितसर्वाङ्गस्त्रस्तन्यस्तभुजद्वयः स्वप्स्यसेगाम् समाश्लिष्य दुर्लभाम् प्रमदामिव। प्रवृद्धनिद्रे शयिते त्वयि राक्षसपांसने भविष्यन्ति शरण्यानाम् शरण्या दण्डका इमे। जनस्थाने हतस्थाने तव राक्षसमच्छरैः निर्भया विचरिष्यन्ति सर्वतो मुनयो वने। अद्य विप्रसरिष्यन्ति राक्षस्यो हतबान्धवाः बाष्पार्द्रवदनादीना भयादन्यभयावहाः। अद्य शोकरसज्ञास्ता भविष्यन्ति निरर्थिकाः अनुरूपकुलाः पत्न्यो यासान् त्वम् पतिरीदृशः। नृशंसशीलक्षुद्रात्मन्नित्यम् ब्राह्मणकण्टका त्वत्कृते शङ्कितैरग्नौ मुनिभिः पात्यते हविः। तमेवमभिसंरब्धम् ब्रुवाणम् राघवम् वने खरो निर्भर्त्सयामास रोषात् खरतरस्वरः। दृढम् खल्ववलिप्तोऽसि भयेष्वपि च निर्भयः। वाच्या वाच्यम् ततो हि त्वम् मृत्योर्वश्यो न बुध्यसे। कालपाशपरिक्षिप्ता भवन्ति पुरुषा हि ये कार्याकार्यम् न जानन्ति ते निरस्तषडिन्द्रियाः। एवमुक्त्वा ततो रामम् संवृध्य भ्रुकुटिम् ततः सददर्श महासालमविदूरे निशाचरः। रणे प्रहरणस्यार्थे सर्वतो ह्यवलोकयन् सतमुत्पाटयामास सन्दष्टदशनच्छदम्। तम् समुत्क्षिप्य बाहुभ्याम् विनर्दित्वा महाबलः राममुद्दिश्य चिक्षेप हतस्त्वमिति चाब्रवीत्। तमापतन्तम् बाणौघैश्छित्त्वा रामः प्रतापवान् रोषमाहारयत्तीव्रम् निहन्तुम् समरे खरम्। जातः स्वेदस्ततो रामो रोषरक्तान्तलोचनः निर्बिभेदसहस्रेण बाणानाम् समरे खरम्। तस्य बाणान्तराद्रक्तम् बहु शुश्रावफेनिलम् गिरेः प्रस्रवणस्येव धाराणाम् च परिस्रवः। विकलः सकृतो बाणैः खरो रामेण संयुगे मत्तो रुधिरगन्धेन तमेवाभ्यद्रवद्रुतम्। तमापतन्तम् सङ्क्रुद्धम् कृतास्त्रो रुधिराप्लुतम् अपासर्पद्वित्रिपदम् किञ्चित् त्वरितविक्रमः। ततः पावकसङ्काशम् वधाय समरे शरम् खरस्य रामो जग्राह ब्रह्मदण्डमिवापरम्। स तद्दत्तम् मघवता सुरराजेन धीमता सन्दधे च स धर्मात्मा मुमोच च खरम् प्रति। स विमुक्तो महाबाणो निर्घातसमनिस्वनः रामेण धनुरायम्य खरस्योरसि चापतत्। सपपातखरो भूमौ दह्यमानः शराग्निना रुद्रेणेव विनिर्दग्धः श्वेतारण्ये यथान्धकः। सवृत्र इव वज्रेण फेनेन नमुचिर्यथा बलोवेन्द्राशनिहतो निपपात हतः खरः। एतस्मिन्नन्तरे देवाश्चारणैः सह सङ्गताः द्वन्द्वभींश्चाभिनिघ्नन्तः पुष्पवर्षम् समन्ततः। रामस्योपरि संहृष्टा ववर्षुर्विस्मितास्तदा
अर्धाधिकमुहूर्तेन रामेण निशितैः शरैः 14 सहस्राणि रक्षसाम् कामरूपिणा खरदूषणमुख्यानाम् निहतानि महामृधे अहो बत महत्कर्म रामस्य विदितात्मनः अहो वीर्यमहोदार्ढ्यम् विष्णोरिव हि दृश्यते इत्येवमुक्त्वा ते सर्वे ययुर्देवा यथागतम् ततो राजर्षयः सर्वे सङ्गताः परमर्षयः सभाज्यमुदिता रामम् सागस्त्या इदमब्रुवन् एतदर्थम् महातेजा महेन्द्रः पाकशासनः शरभङ्गाश्रमम् पुण्यमाजगाम पुरन्दरः आनीतस्त्वमिमम् देशमुपायेन महर्षिभिः येषाम् वधार्थम् शत्रूणाम् रक्षसाम् पापकर्मणाम् तदिदम् नः कृतम् कार्यम् त्वया दशरथात्मजा स्वधर्मम् प्रचरिष्यन्ति दण्डकेषु महर्षयः एतस्मिन्नन्तरे वीरो लक्ष्मणः सह सीतया गिरिदुर्गाद्विनिष्क्रम्य संविवेशाश्रमे सुखी ततो रामस्तु विजयी पूज्यमानो महर्षिभिः प्रविवेशाश्रमम् वीरो लक्ष्मणेनाभिपूजितः तम् दृष्ट्वा शत्रुहन्तारम् महर्षीणाम् सुखावहम् बभूव हृष्टा वैदेही भर्तारम् परिषस्वजे मुदा परमया युक्ता दृष्ट्वा रक्षोगणान् हतान् रामम् चैवाव्ययम् दृष्ट्वा तुतोष जनकात्मजा ततस्तु तम् राक्षससङ्घमर्दनम् सम्पूज्यमानम् मुदितैर्महात्मभिः पुनः परिष्वज्य मुदान्वितानना बभूव हृष्टा जनकात्मजा तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 30 सर्गः।